श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आता धूप आरती सुरू होत आहे। सर्वांनी एका सुरात आरती म्हणावी। अब धूप आरती शुरू हो रही है, आप सब एक सुर में आरती गाइए। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। आरती साई बाबा सौख्यदातार जीवा चरण रजातली द्यावा दासा विसावा भक्ता विसावा। आरती साई बाबा जाळूनी आनंद सस्वरूपी राहे दंग मोक्ष जनादावी निज डोळा श्रीरंग डोळा श्रीरंग। आरती साई बाबा जयामनी जैसा भाव तया तैसा अनुभव दाविसी दया गना ऐसी तुझी ही माव तुझी ही माव। आरती साई बाबा तुमचे नाम ध्याता हरे संस्कृती व्यथा अगाध तव करणी मार्ग दाविसी अनाथा दाविसी अनाथा। आरती साई बाबा कलियुगी अवतार सगुण पर ब्रह्म साचार अवतीर्ण झालासे स्वामी दत्त दिगंबर दत्त दिगंबर। आरती साई बाबा आठा दिवसा गुरुवारी भक्त करी दिवारी प्रभु पद पाहावया भव भय निवारी भय निवारी। आरती साई बाबा माझा निज द्रव्य ठेवा तव चरण रज सेवा मागणे हेची आता तुम्हा देवाधिदेवा देवाधिदेवा। आरती साई बाबा इच्छित दीन चातक निर्मल तोय निज सुख पाजावे माधवाया सांभार आपुली भाग आपुली भाग। आरती साई बाबा सौख्यदातार जीवा चरण रजातली। द्यावा दासा विसावा भक्ता विसावा आरती साई बाबा। शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर। शुद्ध भक्ती चंद्र भागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा। याव याव अवघेशन करू बाबांसी वंदन साईंसी वंदन करू बाबांसी वंदन। घडू म्हणे बाबा साई भाव पाव माझे आई पाव माझे आई धाव पाव माझे आई। घालेल डांगड वंदिन चरण डोळ्यान पाहिन रूप तुझे प्रेमे अलिंगिन आनंद पूजिन भावे ओवाळीन पडे नाम। त्वमेव माता च पिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृति स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायति समर्पयामि। अच्युतं केशवं राम नारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभं जानकी नायकं रामचन्द्रं भजे। हरे राम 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 हरे हरे। हरे कृष्ण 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 हरे हरे। श्री गुरुदेव दत्त अनंता तुला दे कसे रे स्तवावे अनंता तुला दे कसे रे नमावे। अनंत मुखांचा शिणे शेष गाता नमस्कार साष्टांग श्री साईनाथा। स्मरावे मनी त्वत्पदा नित्य भावे पुरावे तरी भक्तीसाठी स्वभावे। तरावे जगातारुणी my दादा नमस्कार साष्टांग श्री साईनाथा। वसे जो सदा दावया संत लीला दिसे आद्यलोकां परिचो जनाला। परी अंतरी ज्ञान कैवल्य दाता नमस्कार साष्टांग श्री साईनाथा। परालाधला जन्म महामानवाचा करा सार्थका साधनी भूत साचा। धरो साई प्रेमा घडाया हंता नमस्कार साष्टांग श्री साईनाथा। करावे करे सान अल्पज्ञ बाला करावे अमाधन्य जंबो निघाला। मुखी घाल प्रेमे खरा ग्रास आता नमस्कार साष्टांग श्री साईनाथा। सुराधिक ज्यांच्या पदा वंदितादी शुगाधिक ज्यांते समानत्व देते। प्रयागादि तीर्थे पदे नम्र होता नमस्कार साष्टांग श्री साईनाथा। तुझ्या ज्या पदा पाहता गोपबाली सदा रंगलेचे स्वरूपे मिळाले। करी रास क्रीडा सवे कृष्णनाथा नमस्कार साष्टांग श्री साईनाथा। तुला मागतो मागणे एक द्यावे करा जोडितो दीन अत्यंत भावे। कवी मोहनी राज हातारी आता नमस्कार साष्टांग श्री साईनाथा। ऐसा येई बा साई दिगंबरा अक्षय रूपावतारा सर्वहि व्यापक तू श्रुतिसारा अनुसया त्रिकुमारा बाबा येई बा। जप प्रतिदिवसे कोल्हापुर भिक्षे निर्मल नदी तुंगा जलप्राशे निद्रामाहुर देशे ऐसा येवा धोळे लोंबतसे वाम करे त्रिशूल डमरुधारी भक्ता वरद सदा सुखकारे देशील मुक्तिकारे ऐसा येवा पाये पादुका जपमाला कमंडलो मृगशाला धारण कर शिवा रागजटा मुकुट शोभतो माथा ऐसा येवा तत्पर तुझ्या या जे ध्याने अक्षय त्यांचे सदने लक्ष्मी वास करे दिनरजने रक्षसे संकट वारुणी ऐसा येवा या परी ध्यान तुझे गुरुराया दृश्य करे नयनाया पूर्णानंद सुखे काया लावेसे हरे गुण गाया ऐसा येवा जय दिगंबरा अक्षय रूपावतारा सर्व हे व्यापक तो श्रुतिसारा अनुसया त्रिकुमारा बाबा येवा सदा सत्स्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थान संवारहेतुं स्वभक्तेक्षयामानुषं दर्शयन्तं नमामीश्वरं सद्गुरु साईनाथं भवद्वान्तविद्वौ समार्तण्डविद्यं मनोवागतीतं मुनिर्ध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणत्वं नमामीश्वरं सद्गुरु साईनाथं भवाम्भोधिमग्नार्दितानां जनानां स्वबाधाश्रितानां स्वभक्ते प्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरु साईनाथं सदानीम्बवृक्षस्य मूलाधिवासात् सुदास्त्राभिडन्तीप्तमप्यप्रियन्तं तरुं कल्पवृक्षाधिकं साधयन्तं नमामीश्वरं सद्गुरुं साईनाथं सदा कल्पवृक्षस्य तस्याधिमूले भवद्भावबुद्ध्या समर्यादिसेवा ऋणां कुर्वतां भुक्तिभुक्ति प्रदन्तं नमामीश्वरं सद्गुरुं साईनाथं अनेकाश्रुतातर्क्यलीला विलासे समावेशकृतेशानभास्वत्प्रभावम् अहं भावयेनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरु साईनाथं सतां विश्रमाराममेवाभिरामं सदा सज्जनैः संस्तुतं सन्नमद्भि जनामोददं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरु साईनाथम् अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं राममेवावतीर्णं भवद्दर्शनात् सम्पुनीत प्रभोऽहं नमामीश्वरं सद्गुरुं साईनाथं श्री साईश कृपानिधे नृणां सर्वार्थ सिद्धप्रद युष्मत्पादरज प्रभावमतुलं दातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रावितोऽसि प्रभो श्रीमत्साई परेश पादकमलान् नान्यच्छरण्यं मम साई रूपधर राघवोत्तमं भक्तकाम विबुध ध्रुवं प्रभु माययोपादचित्तशुद्धये चिन्तयाम्यहर्निशं मुदा। शरत्सुधांशु प्रतिमं प्रकाश कृपातपात्रं तव साईनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु उपासनादेवत साईनाथ स्तवैर्मयोपासनिनां स्तुतस्त्वं रणे मनोन्मे तव पादयुगमे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजन्मार्जित पाप संशयो भवेत् भवत्पाद सरोज दर्शनात् क्षमस्व सर्वान् अपराध पुञ्जकान् प्रसीद साई सद्गुरो दयानिधे श्री साईनाथ चरणामृत पूर्ण चित्ता सत्पाद सेवनरता सततं च भक्त्या संसारजन्य दुरितो निर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ति। सूत्रमेतत् पठेत् भक्त्या यो नरस्तन्मना सदा सद्गुरु साईनाथस्य कृपापात्रं भवेत् ध्रुवम्। रुसो मम प्रियाम्बिकामजवरी पिताये रुसो रुसो मम प्रियाङ्गना प्रियसुतात्मजाहि रुसो रुसो भगिनी बन्धुहि श्वशुर सासुमायि रुसो न दत्त गुरु साई मामजवरी कधीहि रुसो कुसो न सुनबाई त्या मजन भ्रातृजाया पुसो कुसो न प्रिय सोय रे प्रिय सगे न ज्ञाती पुसो कुसो सुहृदना सखा स्वजननाप्त बन्धु पुसो परी न गुरु साई मामजवरी कधीहि रुसो कुसो न बला मुले तरुण वृद्धहीना पुसो कुसो न गुरु दापुटे मजन थोर साने पुसो कुसो न च भले बुरे सुजन साधुहीना पुसो परी न गुरु साई मामजवरी कधीहि रुसो रुसो चतुर तत्त्ववित् विबुध प्राज्ञ ज्ञानी रुसो रुसो हि विदुषी स्त्रिया कुशल पंडिता हि रुसो रुसो महिपतीयते भजक तापसी हि रुसो न दत्त गुरु साई मामजवरी कधीहि रुसो रुसो कवि ऋषि मुनि अनघ सिद्ध योगी रुसो रुसो हि गृह देवता निकुल ग्राम देवी रुसो रुसो खल पिशाच हि मलिन डाकिनी रुसो न दत्त गुरु साई मामजवरी कधीहि रुसो रुसो मृग खग कृमि अखिल जीव जन्तु रुसो रुसो विटप प्रस्तरा अचल आपगाब्धि रुसो रुसो खपवनाग्निवार अवनि पंचतत्त्वे रुसो न दत्त गुरु साई मामजवरी कधीहि रुसो रुसो विमल किन्नरा अमल यक्षिणी हि रुसो रुसो शशिखगादिः पगनि तारकाहि रुसो रुसो अमर। पाहि अदय धर्म राजा रुसु दत्त गुरु साई मामजवरी कधी रुसो रुसो मन सरस्वती चपल चित्त तेहि रुसो रुसो वपुदिशाखिला कठीण काल तो हि रुसो रुसो सकल विश्व हि मयि तो ब्रह्म गोल रुसो दत्त गुरु साई मामजवरी कधी रुसो विमूढ म्हणून असो मजन मत्सराहीडसो पदाभिरुचि उल्लसो जनन कर्दमीनाभसो न दुर्गधृतीचा धसो अशिव भाव मागे कसो प्रपंची मन हे रुसो दृढ विरक्ती चित्ती ठसो कोणाचे घृणा नसो न च स्पृहा कशाची असो सदैव हृदये वसो मनसि ध्यानी साई वसो पदे प्रणयवो रसो निखिल दृश्य बाबा दिसो दत्त गुरु साई मा उपरि याचनेना रुसो। हरि ओम। यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानसजन्त यत्र पुरवे साध्या सन्ति देवाः। ॐ राजाधिराजाय प्रसेयसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान काम कामाय मह्यं कामेश्वरो वै श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यात् एषा सार्वभौमः सर्वा युषान्दादात् परार्धात् पृथिवी समुद्रपर्यन्ताया एकराळतिदप्येष श्लोको मृगेतो मरुतः परिवेष्टारो मरुतस्यावसंगृहे आवीक्षितस्य कामप्रेर विश्वे देवा सभासदयते श्रीनारायण वासुदेवाय सचिदानंद सद्गुरु साईनाथ महाराज के जय। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा परार्धं विहितमवेदं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री प्रभो साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। राजा श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय। हरिः ॐ। इदं विष्णुरविचक्रमे त्रिधानि दधे पदम् समूढमस्य भाग्योसुरे स्वाहा। विष्णोः कर्माणि पश्यत जतो व्रतानि पस्पशे। इन्द्रस्य जुजियाः सखा तद्विष्णोः परमं पदगो सदा पश्यन्ति सूरयः। दिवीव चक्षुराततम् विभुं वेणुनादं चरन्तं दुरन्तं स्वयं लीलया गोपवेशं दधानं गवां वृन्दकानन्दनं चारुहासं परब्रह्मलिङ्गं भजे पाण्डुरङ्गं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे चरणकमलेभ्यो नमः। चन्दनं समर्पयामि। त्वां गन्धर्वा अखडौस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मादमुच्यत। चन्दनं समर्पयामि। चन्दनस्योपरि अक्षतां समर्पयामि। कुलायिनि घृतवती पुरन्धिः स्योने सीद सदने पृथिव्याः। अभित्वा रुद्रावसवो गृह्णन्त्विमा ब्रह्मबीभिः सौ भगायाश्विनाध्वर्जु साधयतामिह त्वा। हरिद्रादि सकल सौभाग्यमाङ्गलिकद्रव्याणि समर्पयामि। सेवन्तिकापकुलचम्पकपाटलाब्जैः पुन्नागजातिकरवीररसालपुष्पैः बिल्वप्रवालतुलसीदलमालतीभिस्त्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भव पुष्पाणि तुलसीदलपत्राणि समर्पयामि। सायंकाले नैवेद्यः। अन्नपतेन्नस्य नूदे जनमीवस्य सुखमिनः प्रप्रदातारन्तारिख ऊरजन्नो देहिद्विपदे चतुःपदे चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रं प्रोक्षयेत्। ऋतन्त्वा सत्येन परिखिञ्जामि धेनुमुद्रयाम् अमृतीकृत्य ग्रासमुद्रया। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यमध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे नमः। नैवेद्यं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। शेषोपचारार्थे प्रार्थनापूर्वकनमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय।